श्री सवितृ सूर्य नारायण देवता प्रीत्यर्थम त्रिच अर्घ्य प्रदान पूर्वक सूर्य नमस्कारानि च करिष्ये तदंगा शुद्ध्यर्थम वृद्ध्यर्थम शांत्यर्थम अभ्युदयार्थम च महाजने सह स्वस्ति पुण्याः वाचनं करिष्ये आदौ निर्विघ्नेन प्रथमावाप्यर्थम महागणाधिपति पूजां करिष्ये तदंगा कलशाराधनं करिष्ये कलशंगंधपुष्पाक्षतेरभ्यर्चा कलशदंग भद्राज कृष्णवे न्याजगौतमे भागीरथेज विख्याता पंचगंगा प्रकीर्तिताः आपो वायतकं सर्वं विश्वाभूतान्याप प्राणावा आप पठव आपो नमः भवा यस्मरेत् पुण्डरीकाक्षं सभाख्याभ्यन्तरस्तु पुण्डरीकाक्षाय नमः ओं गणाना पुष्पालीनन गणानां त्वा गणपतिं हवामहे कविं कवीनापमश्रवस्तम ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदाः शृण्वन्नोतिभिस्वेदसादनम् अस्मिन् हरिद्राम्बे सुमुखं श्रीमहागणाधिपतिमावाहयामि स्थापयामि पूजं गणपतिं महागणाधिपतिमावाहयामि स्थापयामि पूजयामि असने देवनस्मात् नानागंधेशसिंगितः आखरे सर्वदेवानां धूपोऽयं प्रतिगृह्यता कोब्बरिकाय कोट्टि उन्नन्न अशोकस्य मध्यमावह जीवनं च दिशो दश साध्यमेकात्मसंयुक्तं मन्निना योजितं प्रियं गृहानमङ्गलं दीपं त्रिलोक्यतिमिरापः भक्त्या दीपं प्रेच्छामि देवाय परमात्मने राहि मां नरकाद्वरा दिव्यज्योतिर्नमोऽस्तु ते साक्षात् प्रत्यक्षदेवं दर्शयामि धूपदीपान्तरहस्ताज्मयं कोब्बरिकाय कोट्टि जन धूपदीपान्तरहस्ताज्मयं समर्पयामि दक्षिणकलशे वास्तुपुरुषमावाहयामि ब्रह्मादेवानां प्रवेकवीनां द्रविप्राणां मेधमृगाणां श्रियनागन्धानागस्वधर्मणानां पवित्रपत्ये द्रेवन् इत्युत्तरकलशे ब्रह्माणमावाहयामि वास्वर्णब्रह्मणे नमः तं पृथिवीदत्तात्रे गन्धं प्रकल्पयामि तं आकाशदत्तात्रे पुष्पं प्रकल्पयामि यं वायुदत्तात्रे धूपं प्रकल्पयामि तं तेजस्तत्तात्रे दीपं प्रकल्पयामि ॐ अमृतदत्तात्रे अमृतनैवेद्यं प्रकल्पयामि संसर्वदत्तात्रे ताम्बूलाद सर्वापचारपूजां प्रकल्पयामि पुण्याहं दीर्घमायुरस्तु शुभापस्तुन्तु सोमनस्तमस्तु अक्षतञ्जारष्टञ्जास्तु अर्चत प्रार्चत प्रेमेधातो अर्चत अर्चं दपुत्रकापदपरन्नदश्वच्यत अर्चत प्रार्चत गन्धद्वारान्तराधर्षां नित्यपुष्टाङ्गरेषिणी ईश्वरेकं सर्वभूतानां ताभ्यः पक्वये श्रीं गन्धापान्तो आजनेते परायणेतोर्वारवन्तपुष्पिनेः हताश्च पुण्डरीकानसमुद्रस्य ग्रहाय मे अलङ्करणार्थमक्षता पान्तो पुष्पाणि पान्तो सौमङ्गल्यं जास्तु ताम्बूलानि पान्तो स्वश्रेयसमस्तु दक्षिणा पान्तो बहुधा సబ్స్క్రైబ్ చేయండి రెగ్యులర్ నోటిఫికేషన్స్ కోసం బెల్ బటన్ ని ప్రెస్ చేయండి